ओम श्री गणेशाय नमः। श्री गणेश पंचरत्न स्तोत्रम्। मुदाकरात्यमोदकं सदा विमुक्त साधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकाय नायकं विनाशिते बदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न दाधिकापद्दुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरुदरं वरं वरेभ कावरक्षकम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्ववर्चणम् प्रचन्तनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तकम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पंचरत्नमाधरेण योऽन्वहम् प्रजलपति प्रभातके हृदस्मरेन् गणेश्वरम् अरोगतां दोषतां सुसाहितीं सुपुत्रतां समाहिताष्टयुष्टभूतिभव्यपयति सोचिरात् मुदाकरात्यमोदकं सदा विमुक्तसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकाय नायकं विनाशिते बदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न दाधिकापद्दुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरुदरं वरं वरेभ कावरक्षकम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्ववर्चणम् प्रचन्तनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तकम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पंचरत्नमाधरेण योऽन्वहम् प्रजलपति प्रभातके हृदस्मरेन् गणेश्वरम् अरोगतां दोषतां सुसाहितीं सुपुत्रतां समाहिताष्टयुष्टभूतिभव्यपयति सोचिरात् मुदाकरात्यमोदकं सदा विमुक्तसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकाय नायकं विनाशिते बदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न दाधिकापद्दुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरुदरं वरं वरेभ कावरक्षकम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्ववर्चणम् प्रचन्तनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तकम्
हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पंचरत्नमाधरेण योन्वहं प्रजलपति प्रभातके हृदय स्मरेन् गणेश्वरम् अरोगतां दोषतां सुसाहितीं सुपुत्रतां समाहिताष्टयुष्टभूतिभव्यपयति सोचिरात् मुदा करात्यमोदकं सदा विमुक्तसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकाय नायकं विनाशिते बदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न दाधिकापद्दुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरेभ कावरक्षकम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्ववर्चणम् प्रचन्तनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तकम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पंचरत्नमाधरेण योन्वहं प्रजलपति प्रभातके हृदय स्मरेन् गणेश्वरम् अरोगतां दोषतां सुसाहितीं सुपुत्रतां समाहिताष्टयुष्टभूतिभव्यपयति सोचिरात् मुदा करात्यमोदकं सदा विमुक्तसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकाय नायकं विनाशिते बदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न दाधिकापद्दुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरेभ कावरक्षकम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्ववर्चणम् प्रचन्तनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तकम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पंचरत्नमाधरेण योन्वहं प्रजलपति प्रभातके हृदय स्मरेन् गणेश्वरम् अरोगतां दोषतां सुसाहितीं सुपुत्रतां समाहिताष्टयुष्टभूतिभव्यपयति सोचिरात् मुदा करात्यमोदकं सदा विमुक्तसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकाय नायकं विनाशिते बदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न दाधिकापद्दुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरेभ कावरक्षकम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्
अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्ववर्चणम् प्रचन्तनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तकम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदस्मरेन् गणेश्वरम् अरोगतां दोषतां सुसाहितीं सुपुत्रतां समाहिताष्टयुष्टभूतिभव्यपयति सोचिरात् मुदाकरात्यमोदकं सदा विमुक्तसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकयनायकं विनाशिते बदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न दाधिकापद्दुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभ कावरक्षकम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्ववर्चणम् प्रचन्तनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तकम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदस्मरेन् गणेश्वरम् अरोगतां दोषतां सुसाहितीं सुपुत्रतां समाहिताष्टयुष्टभूतिभव्यपयति सोचिरात्